अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वदरुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। Hmm. 133 पर्यन्तम् अस्माभिः चर्चितः विषयः। तत्र सर्वमपि वेदमूलकम् इति विषयः चलति। कारिका 33तः 35 पर्यन्तम्। तर्हि 33 इत्यस्य विवरणम् अस्माभिः कृतम्। न जात्वकर्तृकं कश्चित् आगमं प्रतिपद्यते बीजं सर्वागमापाये त्रय्येवातो व्यवस्थिताः इति। एतावत्पर्यन्तम् अस्माभिः चर्चितः विषयः। तर्हि तत्र अग्रे इतोपि अग्रे चर्चा अग्रे गच्छति। यदा एते सर्वे ऋषिप्रणीतानि दर्शनानि सन्ति। यदि ऋषिप्रणीतानि दर्शनानि यदि नश्यति अर्थात् तस्य यदा कदाचित् तस्य नाशः भवति अर्थात् नष्टं भवति, तथापि धार्मिकमूल्यानां सहायकरूपेण अनाद्यनन्त श्रुतयः सुरक्षितरूपेण भवति इति विषये आचार्यः प्रतिपादयति। अर्थात् एवमस्ति, आगमानां विच्छेदे, ननु आगमानां विच्छेदे, आगमाः इत्युक्ते दर्शनानि, तन्मूलभूतश्रुतीनाम् अस्मदाद्य प्रत्यक्षतया धर्मानुष्ठान विच्छेदोपि स्यात्। अर्थात आगमानां विच्छेदे, आगम दर्शनानां दर्शनेषु नष्टेषु तन्मूलभूतश्रुतीनाम् अस्मदाद्य प्रत्यक्षतया धर्मानुष्ठान विच्छेदः, अर्थात एतत् सर्वं नष्टं भवति चेत् धर्मानुष्ठान विच्छेदः भवति वा इति प्रश्नः। धर्मानुष्ठान विच्छेदोपि स्यात्, धर्मानुष्ठानस्य विच्छेदः अपि भवितुमर्हति खलु इति प्रश्नः। तस्य उत्तररूपेण तस्य विषये श्रुतीनां कापि समस्या नास्ति। आगमानां विनाशे तस्य आगमानां मूलभूतश्रुतीनामपि अज्ञानेन वयं न जानीमः तत् किमस्ति इति। तेन कारणेन अस्मदाद्य अप्रत्यक्षतया वयं न जानीमः, अज्ञानमस्ति तस्मिन् विषये, श्रुतीनां विषये। दर्शनानि तु नष्टानि भवन्ति चेत् श्रुतीनामपि अज्ञानेन धर्मानुष्ठान विच्छेदः भवति खलु इति प्रश्नः। दर्शनानि नष्टानि भवन्ति, श्रुतीनां विषये अज्ञानं भवति, तेन कारणेन धर्मानुष्ठान विच्छेदः भवेत् इति आशंकाम् उपस्थाप्य तस्य उत्तरम् आचार्यः अनया कारिकया करोति। कारिकां पठित्वा अग्रे गच्छामः। अस्तं यातेषु वादेषु
अस्तम्यातेषु वादेषु कर्तृष्वन्येषु असत्स्वपि कर्तृष्वन्तेष्वसति श्रुतिस्मृत्युदितं धर्मं श्रुतिस्मृत्युदितं धर्मं न लोको व्यतिवर्तते न लोको वर्तते। पुनरेकवारम् अस्तं यातेषु वादेषु असंयातेषु वादेषु कर्तृष्वन्येषु असत्स्वपि कर्तृष्वन्येषु सत्त्वपि श्रुतिस्मृत्युदितं धर्म श्रुतिस्मृत्युदितं धर्मं न लोको व्यतिवर्तते न लोको व्यतिवर्तते। अस्तं यातेषु वादेषु कर्तृषु अन्येषु सत्स्वपि श्रुतिस्मृत्युदितं धर्मं न लोकः व्यतिवर्तते इति अस्ति। व्यतिवर्तते इत्युक्ते न अतिक्रमति इत्युक्ते तस्य विच्छेदः न भवति इति। न व्यतिवर्तते न अतिक्रामति। व्यतिवर्तते इत्युक्ते अतिक्रामति इत्यर्थः। व्यवच्छिद्यते इत्यर्थः। न व्यवच्छिद्यते न व्यवच्छिद्यते किं न व्यवच्छिद्यते न व्यतिवर्तते धर्मं न व्यतिवर्तते धर्मं न व्यतिवर्तते इत्युक्ते धर्माधर्मव्यवस्थायाः उल्लङ्घनं न भवति इति उच्यते। धर्माधर्मव्यवस्थायाः उल्लङ्घनं न भवति कदा वादेषु अस्तं यातेषु इति। वादेषु अस्तं यातेषु सति सति सप्तमी अस्ति। वादेषु इत्युक्ते विविध दर्शनेषु इत्यर्थः। नष्टेषु इति सति सप्तमी अस्ति। अर्थात् यदा भिन्न भिन्न दर्शनानि नष्टानि भवन्ति तदा इत्यर्थः। न्याय वेदान्त सांख्यादिषु वादेषु इति। वादेषु इति धर्मशास्त्रेषु इति अर्थः। अस्तं यादेषु इत्युक्ते विनष्टेषु इति अर्थः। अस्तं यादेषु अस्तं गच्छति चेत् अर्थात् नष्टं भवति चेत् विनष्टेषु अन्येषु कर्तृषु असत्स्वपि एतदनन्तरम् अन्येषां कर्तॄणाम् अभावेपि धर्मशास्त्रप्रणयेतृषु असत्सु अनुत्पन्नेषु अर्थात् पूर्वं यत् जातं सांख्य न्याय वेदान्तादि दर्शनानि नष्टानि। अनन्तरम् अग्रिम दर्शनकाराः न उद्भूताः, नवीनाः दार्शनिकाः न आगताः तथापि इत्यर्थः। अर्थात् पूर्वं यत् आसीत् तन्नष्टेषु आसन्, तदनन्तरं नवीनतया दार्शनिकाः न उत्पन्नाः तथापि इत्यर्थः। वादेषु अस्तं यादेषु अन्येषु कर्तृषु असत्सु अपि कालेषु लोकः स्मृतिश्रुत्युदितं धर्मं लोकः श्रुति स्मृत्युदितं धर्म श्रुति विहितानि कर्माणि इत्यर्थः। श्रुति विहितानि कर्माणि स्मृति विहितान् भक्ष्याभक्ष्यादि नियमान् च एतद् भोक्तुं शक्यते एतद् भोक्तुं न शक्यते एतद् कर्तुं शक्यते एतद् कर्तुं न शक्यते इति भक्ष्याभक्ष्य नियमाः स्मृति विहिताः। कर्तव्याकर्तव्य विषयाः स्मृति विहिताः। विधयाः सर्वे सामान्यतः विधि तत्र स्मृति ग्रन्थेषु भवति।
तर्हि श्रुतिविहितानि कर्माणि स्मृतिविहितान् भक्ष्याभक्ष्यादि नियमान् च न व्यतिवर्तते। तस्य कारणं श्रुतेः संस्कारः तिष्ठति इत्यर्थः। तदेव उक्तं किमस्ति तत्र धर्मं न व्यतिवर्तते। अर्थात् धर्मं नाम कीदृशं धर्मं? श्रुतिस्मृत्युदितं धर्मं। श्रुतौ किं धर्मं? श्रुतौ किमस्ति? तत्र उक्तं श्रुतिविहितानि कर्माणि। स्मृतौ स्मृतिविहितान् भक्ष्याभक्ष्यादि नियमान्। महाभाष्ये पठितवन्तः। न ग्राम्य कुक्कुडो भोक्तव्यः इत्यादि तत्र वदति। पञ्चनखा भक्ष्याः इत्यादि भक्ष्याभक्ष्य नियमाः भवन्ति। ते सर्वे नियमाः स्मृतिविहिताः। तर्हि स्मृतिविहितानां नियमानां न तु श्रुतिविहितानां कर्मणां च व्यतिवर्तनं नाम न भवति। इत्युक्ते तद्धर्मं न अतिक्रमति। तस्य धर्मस्य अतिक्रमः अथवा तत्र किमस्ति? तत्र शाब्दं वा अशाब्दं वा स्मरणम् अङ्गीकृत्य धर्मानुष्ठान परंपरा न कदाचिदपि व्यवच्छिद्यते इति भावः। श्लोकस्य आशयः कः? श्लोकस्य आशयः एषः अस्ति। तत्र शाब्दिकं स्मरणं भवति, अन्यथा व्यावहारिकम् अशाब्दं वा स्मरणं भवति। श्रुतीनां तत्स्मरणम् अङ्गीकृत्य तत्स्मरणेन किं भवति? धर्मानुष्ठान परंपरा। धर्मानुष्ठानस्य या काचित् परंपरा प्रचलिता वर्तते सा परंपरा न कदाचिदपि व्यवच्छिद्यते, विच्छेदः न भवति इत्यर्थः। इत्युक्ते श्रुति परंपरा या अस्ति सा परंपरा अविच्छेदेन अग्रे गच्छति। दर्शनानि नष्टानि भवति चेदपि, नवीनाः दार्शनिकाः न उत्पन्नाः चेदपि धर्म परंपरा धर्मस्य स्थितिः भवत्येव इति आचार्यः अनया कारिकया उच्यते। अत्र अत्यन्त एका सरला कारिका एषा। अस्तम् अर्थात् वादेषु अस्तं यातेषु अन्येषु कर्तृषु असत्सु अपि कालेषु इति अस्माभिः अध्याकर्तव्यं। कालेषु इति तत्र नास्ति। अन्येषु कर्तृषु असत्स्वपि कालेषु लोकः स्मृतिश्रुत्युदितं धर्मं न व्यतिवर्तते इत्यर्थः। श्रुतिश्रुत्युदितं धर्मं न व्यतिवर्तते, न उल्लङ्घते इत्यर्थः। अथवा किं वदामः? न अतिक्रमते, न व्यवच्छिद्यते इत्यर्थः। तावदेव एतस्य विषये वक्तव्यमस्ति। पठामः कारिकाम्। अस्तं यातेषु वादेषु कर्तृष्वन्येषु असत्स्वपि श्रुतिस्मृत्युदितं धर्मं न लोको व्यतिवर्तते। एतस्मिन् विषये अग्रिमा कारिका समानः विषयः अग्रे। ज्ञाने स्वाभाविकेनार्थः शास्त्रै कश्चन विद्यते। धर्मो ज्ञानस्य हेतुश्चेत् तस्यां नायो निबन्धनम्।
तस्यां नायो निबन्धनम्। पुनरेकवारं ज्ञाने स्वाभाविकेनार्थः ज्ञाने स्वाभाविकेनार्थः शास्त्रैः कश्चन विद्यते शास्त्रे कश्चन विद्यते। धर्मो ज्ञानस्य हेतुश्चेत् धर्मो ज्ञानस्य हेतुश्चेत् तस्यां नायो निबन्धनम्। तस्यां नायो निबन्धनम्। तत्र एवमस्ति, ज्ञाने स्वाभाविकेन स्वाभाविके ज्ञाने स्वाभाविके न अर्थः शास्त्रैः कश्चन विद्यते। धर्मः ज्ञानस्य हेतुः चेत् तस्य आम्नायः निबन्धनम् इति अस्ति। ज्ञाने स्वाभाविके न अर्थः शास्त्रैः कश्चन विद्यते। धर्मो ज्ञानस्य हेतुश्चेत् तस्य आम्नायः निबन्धनम् इति तत्र पदच्छेदः। तत्र एवमस्ति, समस्त आगमानामपि धर्मव्यवस्था अर्थात सर्व आगमेषु प्रतिपादिता या धर्मव्यवस्था भवति सा धर्मव्यवस्था वेदमूलकमस्ति इति अनया कारिकया कथयति। सर्वोऽपि सर्वापि धर्मव्यवस्था वेदमूलिका इति अस्ति। ज्ञाने ज्ञाने इति कस्यचित् इति वयं तत्र किञ्चित् अध्याहारं कुर्मः। कस्यचित् कपिलादेः इत्यर्थः। कस्यचित् इत्युक्ते कपिलातः, कपिलः वा गणकणातः वा गौतमः वा यः कोऽपि ये दार्शनिकाः तेषु कस्यचित् कपिलादेः स्वाभाविके ज्ञाने ज्ञाने स्वाभाविके सति ज्ञाने स्वाभाविके सति इत्युक्ते तेषां ज्ञानाय अन्यस्य कस्यापि प्रमाणस्य अपेक्षा नास्ति चेत् तदेव स्वाभाविके इत्युक्ते प्रमाणान्तर अनपेक्षे इत्यर्थः। प्रमाणान्तर अनपेक्षे इति अर्थात् तेषां तैः उक्ता या धर्माधर्मव्यवस्था स्वाभाविके सति। स्वाभाविके इत्युक्ते कः अर्थः? प्रमाणान्तर अनपेक्षे इति अर्थात् ते स्वयमेव उक्तवन्तः तेषां दर्शनानां कृते अन्यस्य कस्यापि तत्र प्रमाणस्य आवश्यकता नास्ति चेत् तदेव स्वाभाविके इति। प्रमाणान्तर अनपेक्षे सति ज्ञाने ज्ञाने इत्युक्ते धर्माधर्मविषयके इष्यमाणे शास्त्रैः तेषां शास्त्रैः दर्शनैः कपिलादिदर्शनैः कश्चन अर्थः किमपि प्रयोजनं न विद्यते इति। अर्थात् तेषां तैः यदुक्तं तस्य प्रामाणिकता न भवति यदि अन्यद् वेदमूलकत्वं वा श्रुतिमूलकत्वं नास्ति चेत्। श्रुतिप्रमाणम् अस्ति इति कृत्वा कपिलादीनां दार्शनिकानाम् आगमानां महत्त्वमस्ति। अन्यथा तत् पौरुषेयम्। अन्यथा किं भवति? तेषां यदि स्वाभाविकं ज्ञानमस्ति इत्युक्ते श्रुतिमूलकत्वं श्रुतिप्रमाणत्वं नास्ति चेत् किमस्ति? कपिलादिदर्शनैः सांख्यन्यायादिदर्शनैः कश्चन अर्थः इत्युक्ते किमपि प्रयोजनं न विद्यते। किमर्थं? कपिलादिषु वद्
अन्येषामपि जीवानां स्वत एव धर्माधर्मावबोधसम्भवात् तर्हि यदि श्रुतिप्रमाणत्वं नास्ति तेषां तर्हि सर्वेषामपि प्राणिनां धर्माधर्म अवबोधसम्भवः भवति। तेषामेव किमर्थं भवति? यदि तेषां कथनाय तेषां दर्शनानां कस्यापि प्रमाणस्य आवश्यकता चेत् सर्वेषामपि प्राणिनां स्वस्वदर्शनं भवति, तर्हि तस्य पुनः किं वाल्यू भवति? तस्य कोऽपि मूल्यं न, किमपि मूल्यं नास्ति। तद् किमस्ति? प्रयोजनं न भवति तस्य। वस्तुतः कपिलादीनां दर्शनानां किमस्ति? तत्सर्वं किमस्ति? कीदृशं दर्शनमस्ति तत्सर्वं? वयं यदा वदामः खलु आस्तिकदर्शनानि, वेदमूलकानि, वेदाः प्रमाणं तेषां। तेन कारणेन दर्शनानां वाल्यू अस्ति, मूल्यमस्ति। यदि तत् नास्ति इति चेत् सर्वेषां प्राणिनामेव मम धर्मः अन्येषाम् अन्यः धर्मः एवं भवति। तदेव भवति। यदि एवमस्ति चेत् कपिलादिवत् अन्येषामपि जीवानां स्वत एव धर्माधर्म अवबोधसम्भवात्। सर्वेपि स्वयं धर्माधर्म अवबोधं कुर्यात्। सर्वेपि सर्वधर्माधर्म विषये स्वस्वप्रमाणमानयेत्। तेन प्रयोजनं नास्ति इत्यर्थः। तस्मात् तदेव उक्तं, ज्ञाने स्वाभाविके सति कस्यचित् कपिलादेः ज्ञाने स्वाभाविके सति शास्त्रैः कश्चन अर्थः न विद्यते। धर्मः ज्ञानस्य हेतुः चेत् आम्नायः तस्य निबन्धनम् इति द्वितीया पंक्ति। धर्मः नाम स्मृतिबोधितः स्मृतिबोधितः व्यवहारः इति धर्मः। ज्ञानस्य हेतुः चेत् अर्थात् धर्माधर्म विवेकस्य कारणमस्ति चेत्, धर्मः ज्ञानस्य हेतुः चेत् अर्थात् एतेषाम् अथ कपिलादीनां ज्ञानस्य धर्मः हेतुः इति, तेषामेव धर्मानुग्रहवशात् अतीन्द्रियार्थविषयकं ज्ञानं भविष्यति, न विहितकर्मणां मन्दावबोधानामिति न आगमप्रणयनवैयर्थ्यमिति चेत् तस्य अतीतार्थविषयकज्ञानहेतोः धर्मस्य तदानीम् आम्नायः वेदः निबन्धनं भवति। अर्थात् एते कीदृशाः भवन्ति? एते भवन्ति कीदृशाः? अतीन्द्रियार्थविषयकं ज्ञानं ते जानन्ति कपिलादयः। तस्य ज्ञानस्य धर्मः हेतुः। तेषां यत् ज्ञानमस्ति, कीदृशं ज्ञानमस्ति? धर्माधर्म विवेक ज्ञानमस्ति। तेषां ज्ञानस्य हेतुः किमस्ति? धर्मः। धर्मः नाम श्रुति स्मृति उक्त धर्मः इत्यर्थः। तर्हि धर्मः श्रुतिबोधितः च यः धर्मः ज्ञानस्य हेतुः, तेषां ज्ञानस्य हेतुः चेत् तर्हि तस्य निबन्धनम् आधारः किं स्यात्? यदि भवन्तः वदन्ति तेषां ज्ञानस्य हेतुः धर्मः, व्यवहारः, स्मृतिबोधितः व्यवहारः चेत् आम्नायः तस्य ज्ञानस्य निबन्धनमस्ति। अर्थात् तेषां यद् धर्माधर्म व्यवहारिक ज्ञानमस्ति तस्य आधारः नाम किमस्ति? आम्नायः। आम्नायः इत्युक्ते वेदाः इति अर्थः। आम्नायः इत्युक्ते वेदाः इत्युक्ते तेषाम् अन्यत् किमपि नास्ति, वेदः एव तेषां धर्मस्य, वेदः एव मूलमस्ति, निबन्धनमस्ति। निबन्धनं नाम मूलम् इति अर्थं वक्तुं शक्नुमः, अन्यथा आधारः इति अर्थं वक्तुं शक्नुमः। अर्थात् तेषां कादीनां सर्वेषामपि ज्ञानस्य किं भवति? आम्नायः निबन्धनं भवति, आम्नायः आधारः भवति। आम्नायः इत्युक्ते वेदः। वेदः आधारः अस्ति तेषां ज्ञानस्य, अन्यत् किमपि नास्ति, अन्यत् किमपि नास्ति। अर्थात्
तेषां ज्ञानस्य केषां कपिलादीनां ज्ञानस्य आधारः तत्र किमस्ति धर्मः तस्य धर्मस्य आधारः आम्नायः इति अर्थात् तेषां हेतुः धर्मः ज्ञानस्य हेतुः धर्मः तस्य धर्मस्य निबन्धनम् आधारः वेदः इत्यर्थः एवं तस्य अन्वयः करणीयः ज्ञाने स्वाभाविके सति शास्त्रैः कश्चन अर्थः शास्त्रैः कश्चन अर्थः न विद्यते कोऽपि अर्थः नास्ति किमपि प्रयोजनं नास्ति यदि भवन्तः वदन्ति धर्मः ज्ञानस्य हेतुः इति कपिलादीनां ज्ञानस्य धर्मः हेतुः इति वदति चेत् तस्य धर्मस्य आधारः आम्नायः तत्र धर्मः इत्युक्ते स्मृतिबोधितः व्यवहारः इत्यर्थः तत्र धर्मः इत्यस्य तत्र स्मृतिबोधितः व्यवहारः इत्यर्थः ज्ञानस्य इत्युक्ते धर्माधर्म विवेकस्य इत्यर्थः हेतुः इत्युक्ते कारणम् इत्यर्थः इत्युक्ते ज्ञानस्य कारणं हेतुः धर्मः अस्ति चेत् तस्य धर्मस्य आधारः आम्नायः तस्य निबन्धनं तस्य धर्मस्य निबन्धनम् इत्यर्थः परम्परया प्रत्यक्षतया न परम्परया सः आधारः इत्यर्थः इति तस्य श्लोकस्य आशयः ज्ञाने स्वाभाविके सति शास्त्रैः कश्चन अर्थः न विद्यते धर्मः ज्ञानस्य हेतुः चेत् तस्य आम्नायः निबन्धनम् आम्नायः तस्य निबन्धनम् अस्ति इति उक्तम् पठामः ज्ञाने स्वाभाविकेनार्थः ज्ञाने स्वाभाविकेनार्थः शास्त्रैः कश्चन विद्यते शास्त्रैः कश्चन विद्यते धर्मो ज्ञानस्य हेतुश्चेत् धर्मो ज्ञानस्य हेतुश्चेत् तस्याम्नायो निबन्धनम् तस्याम्नायो निबन्धनम् अस्तु इति तावत्पर्यन्तं कश्चन विषयः प्रतिपादितः इदानीं पुनः अग्रे विषयः अग्रे अनुवर्तते तत्र के विषयाः सन्ति इति वयं पश्यामः इदानीं 135 35 पर्यन्तम् अभवत् 36 37 38 इति कारिकात्रयम् 36 37 38 इति कारिकात्रयम् अनुमानस्यापि पूर्वम् अनुमानस्य खण्डनं कृतं तदापि कुत्रचित् अनुमानस्यापि किमस्ति प्रामाणिकता अस्ति प्रामाण्यम् अस्ति कुत्रचित् तर्कस्यापि अपेक्षा भवति इति वेदमूलक अनुमानस्य प्रामाण्यं प्रतिपादयति वेदमूलकस्य अनुमानस्य प्रामाण्यं तत्र प्रतिपादयति शुष्कतर्कस्य निरसनं करोति शुष्कतर्कः न योजयति परन्तु वेदमूलक अनुमानस्य प्रामाण्यता अस्ति इति आचार्यः 136 37 38 इति कारिकात्रयेण इदानीम् अग्रे प्रतिपादयति तद्वयं पश्यामः इदानीम् अग्रिमा कारिका वेदशास्त्राविरोधी च वेदशास्त्राविरोधी च अविरोधी अस्ति वेदशास्त्राविरोधी च
वेदशास्त्राविरोधी च तर्कश्चक्षुरपश्यताम् तर्कश्चक्षुरपश्यताम् रूपमात्राद्धिवाक्यार्थः रूपमात्रार्थः केवलान्नावतिष्ठते केवलान्नावतिष्ठते पुनरपि एकवारं वेदशास्त्राविरोधी च वेदशास्त्राविरोधी च तर्कश्चक्षुरपश्यताम् तर्कश्चक्षुरपश्यताम् रूपमात्राद्धिवाक्यार्थः रूपमात्राद्धिवाक्यार्थः केवलान्नावतिष्ठते केवलान्नावतिष्ठते इदानीं बहवः आगमाः सन्ति। ते सर्वे आगमाः वेदमूलकाः। तर्हि सर्वेपि वेदस्यैव ज्ञानमस्ति चेत् वेदस्यैव ज्ञानमस्ति चेत् वेदमूलकमस्ति चेत् अन्येषाम् आगमानां कापि आवश्यकता एव नास्ति। सर्वं वेदे एव प्रतिपादितमस्ति, श्रुतौ प्रतिपादितमस्ति। तर्हि अन्येषां ग्रन्थानां का आवश्यकता? तर्हि तदेव पश्यति ननु सर्वागमानां वेदमूलकत्वादेव प्रामाण्ये तर्काख्यं पूर्वोत्तरमीमांसाशास्त्रम् अनर्थकं। तस्य का आवश्यकता अस्ति? निष्प्रयोजनं, निष्फलमस्ति एतत् सर्वं। कारणम् एतत् सर्वं वेदमूलकमस्ति। तन्निर्णेतव्यार्थस्य अस्मदाद् उपलभ्यमान वेदादेव अवगन्तुं शक्यत्वात्। क्यों निष्फल है? किमर्थं निष्फलमस्ति? अरे दर्शन ग्रंथेषु पूर्वमीमांसा वा भवतु, उत्तरमीमांसा वा भवतु, तर्कशास्त्रे वा भवतु, तत्र यत्किमपि निर्णीतमस्ति तस्य अर्थस्य कुतः प्राप्तिः भवति? अस्मदाद्युपलभ्यमान वेदादेव अवगन्तुं शक्यते। अस्माकं हस्ते प्राप्त वेदादेव वयं साक्षात् अवगन्तुं शक्नुमः। यदि एवं साक्षात् अवगन्तुं शक्नुमः तर्हि किमर्थम् एतेषां दर्शनानाम् आवश्यकता? तानि दर्शनानि निष्फलानि भवन्ति, निष्प्रयोजनानि भवन्ति इति प्रश्नः। तस्य प्रश्नस्य उत्तरमस्ति अग्रिमा कारिका। वेदशास्त्र अविरोधी च तर्कचक्षुः अपश्यताम् रूपमात्रात् हि वाक्यार्थः केवलात् न अवतिष्ठते इति उक्तम्। वेदशास्त्र अविरोधी च तर्कचक्षुः अपश्यताम् रूपमात्रात् हि वाक्यार्थः केवलात् न अवतिष्ठते इति अस्ति। वेदशास्त्र अविरोधी यः तर्कः सः श्रुतिमात्रेण अपश्यतां चक्षुः भवति। तत्र विवरणं करोति। अपश्यताम् अर्थात् वेदार्थस्य अवगमनं वेदार्थ निर्णय असमर्थानाम् इत्यर्थः अपश्यताम् इति।
अपश्यताम् इत्युक्ते श्रुतिमात्रेण अपश्यताम्, न पश्यताम्। अर्थात केवलं श्रवणमात्रेण, वेदानां श्रवणमात्रेण वेदार्थम् अवगन्तुम् अपश्यताम्, मन्दावबोधानां मादृशाम् इति स्वयं भर्तृहरिः वदति। मन्दावबोधानां मादृशाम् इति स्वयं मन्दावबोधाः अहमस्मि इति अवगन्तुं न शक्नोमि मया। किं वेदार्थनिर्णय असमर्थः अस्मि अहं तादृशानां। तदेव अपश्यताम् इत्युक्तम्। अपश्यताम् इत्युक्ते वेदार्थनिर्णय असमर्थानां मन्दावबोधानां वेदशास्त्राविरोधी, वेदानां शास्त्र धर्मशास्त्राणां च अविरोधी। अविरोधी इत्युक्ते वेदार्थ व्यवस्थापकः, अर्थात् वेदार्थमेव व्यवस्थापयति तादृशं, विरोधः नास्ति तेषां वेदेन सह, तादृश तर्कः। तर्कः इत्युक्ते पूर्वोत्तरमीमांसालक्षणः तर्कः चक्षुः भवति, अर्थात् तस्य वेदार्थस्य चक्षुः भवति, वेदार्थस्य प्रकाशकं भवति इत्यर्थः। चक्षुः भवति इत्यस्य किं भवति? आगमाः तर्कः चक्षुः भवति। तर्कः इति उपलक्षणं, पूर्व उत्तर मीमांसालक्षणः इति सर्वं तत्र अन्तर्भवति, सर्वाणि दर्शनानि तत्र अन्तर्भवति। तर्हि तर्कः इति उपलक्षणं। तर्कः चक्षुः हि चक्षुः भवति, चक्षुः भवति इति प्रथमपङ्क्ति। पश्यतु, वेदशास्त्राविरोधी यः तर्कः वेदशास्त्राविरोधी भवेत्, वेदशास्त्रविरोधी चेत् न चलति। वेदानां धर्मशास्त्रादीनां च अविरोधी यः तर्कः, अनुकूलः तर्कः, सः अपश्यतां चक्षुः भवति। केवलं श्रुतिमात्रेण अवगन्तुं वेदार्थनिर्णय असमर्थानां चक्षुः भवति इत्युक्ते अर्थप्रकाशकं भवति इत्यर्थः। हि इति अग्रे, हि इत्युक्ते यतः, येन कारणे, यतः केवलात् रूपमात्रात् वाक्यार्थः न अवतिष्ठते। वेदानां वेदमन्त्राणां किमस्ति? केवलाद् रूपमात्रात्, केवलाद् वेदमन्त्रस्य रूपमात्रात्, वेदमन्त्रस्य केवलं स्वरूपग्रहणेन किं न भवति? श्रुतेः, अर्थात् श्रुतिद्वारा यत् कर्तुम् इच्छति वाक्यार्थः, यत् श्रुतेः यः उद्दिष्टः अर्थः न अवतिष्ठते, न अवतिष्ठते, न निश्चितः भवति इत्यर्थः। अर्थात् स्वयं वेदानां साक्षात् श्रुतिमात्रेण अर्थावगमनं कठिनमस्ति, न भवति इत्यर्थः। न निश्चितः भवति इत्युक्ते वेदार्थनिर्णयाय किम् आवश्यकं? तर्काख्यं मीमांसाशास्त्रम् आवश्यकम् इति आवश्यकं। तेन कारणेन उच्यते कुत्रचित्, यस्तर्केण अनुसन्धत्ते स धर्मः वेदः न इतरः। तर्केण यः धर्मः अनुसन्धत्ते सः वेदः एव, न इतरः, अन्यत् नास्ति। तर्हि आशयः एवमस्ति, केवलाद् रूपमात्राद् वेदानां केवलस्वरूपग्रहणेन वाक्यार्थः न अवतिष्ठते, न भवति इत्यर्थः, न निश्चितः भवति इत्यर्थः। अर्थात् वेदमन्त्रेषु यः अर्थः भवति, अन्तरर्थः भवति, तस्य अवगमनाय मीमांसादिदर्शनानाम् आवश्यकता अस्ति। तेन कारणेन वेदेषु निर्णीतः अर्थः एव आगमेषु भवति इति कृत्वा आगमानि निष्फलानि इति वक्तुं न शक्यते। वेदानाम् अर्थावगमनाय
वेदानाम् उद्देशावगमनाय तर्कः अपेक्षितः भवति इति अर्थः। अनिवार्यमस्ति इति अर्थः। अन्वयप्रकारम् एकवारं पुनः पश्यामः। वेदशास्त्राविरोधी यः तर्कः सः, यः तर्कः सः, सः इति नास्ति योजनीयं, सः श्रुतिमात्रेण, श्रवणमात्रेण तद् योजनीयम्, अध्याहार्यं, श्रुतिमात्रेण अपश्यतां चक्षुः, अपश्यतां चक्षुः भवति, भवति इति अध्याहार्यं, तत्र नास्ति। हि, हि इति यतः इत्यर्थे अव्ययम्, हि निपातः केवलात् वेदमन्त्रस्य रूपमात्रात्, केवलात् वेदमन्त्रस्य रूपमात्रात्, वेदमन्त्रस्य इति तत्र नास्ति, अध्याहार्यं, वेदमन्त्रस्य रूपमात्रात् श्रुतेः, श्रुतेः इति तत्र नास्ति, अध्याहार्यं, श्रुतेः वाक्यार्थः न अवतिष्ठते, न निश्चितः भवति इति अन्वयः। पुनरेकवारं वदामि। वेदशास्त्राविरोधी यः तर्कः सः श्रुतिमात्रेण अपश्यतां चक्षुः भवति, हि केवलात् वेदमन्त्रस्य रूपमात्रात् श्रुतेः वाक्यार्थः नावतिष्ठते इति अन्वयः। एतावदेव तस्मिन् विषये वक्तव्यमस्ति। पठामः। वेदशास्त्राविरोधी च, वेदशास्त्राविरोधी च तर्कश्चक्षुरपश्यताम्, तर्कश्चक्षुरपश्यताम् रूपमात्राद्धिवाक्यार्थः, रूपमात्राद्धिवाक्यार्थः केवलान्नावतिष्ठते, केवलानावतिष्ठते। ननु कः वेदतात्पर्यविषयीभूतः अर्थः यदर्थं तर्कापेक्षा इति उच्यते। अर्थात् वेदतात्पर्यविषयभूतः अर्थः तदर्थं तर्कापेक्षा, अर्थात् कुत्र वेदार्थनिर्णयार्थं तर्कस्य अपेक्षा अस्ति इति प्रश्नः, तस्य उत्तरम्। अर्थात् कुत्र वेदतात्पर्यविषयीभूतः अर्थः यदर्थं तर्कापेक्षा, अर्थात् तर्कापेक्षा वेदतात्पर्यविषयीभूता कस्मिन् अर्थे भवति, कथं भवति इति विषये तत्र अग्रिमा कारिका। सतो विवक्षा पारार्थ्यं, व्यक्तिरर्थस्य लैंगिकी, इति न्यायो बहुविधः, तर्केण प्रविभज्यते, पुनरेकवारं। सतो विवक्षा पारार्थ्यं, व्यक्तिरर्थस्य लैंगिकी, इति न्यायो बहुविधः, तर्केण प्रतिभज्यते। ततः अविवक्षा पारार्थ्यं व्यक्तिः अर्थस्य लैंगिकी इति न्यायः बहुविधः तर्केण प्रतिभज्यते। सतः अविवक्षा पारार्थ्यं व्यक्तिः अर्थस्य लैंगिकी इति न्यायः बहुविधः तर्केण प्रविभज्यते।
कुत्र कुत्र तर्कस्य आवश्यकता अस्ति। सतः अविवक्षा अर्थात वाक्यस्य स्वरूपेण कदाचित् वाक्यस्य उद्दिष्टार्थस्य ग्रहणं न संभवति। तादृशस्थानेषु मीमांसादि शास्त्र प्रकारेण युक्तिप्रयोगः करणीयः भवति। तत्र एकः विषयः अस्ति अविवक्षा, अपरः विषयः अस्ति पारार्थ्यं, तृतीयः विषयः अस्ति लैंगिकी व्यक्तिः इति एतादृशस्थानेषु तर्कः आश्रयणीयः भवति इति अस्ति। सतः अविवक्षा, सतः अविवक्षा इत्युक्ते तत्र अविवक्षा इत्युक्ते अर्थस्य उपेक्षा। कुत्रचित् अर्थः अस्ति चेदपि सतः अर्थस्य सतः अविवक्षा करणीया भवति, विवक्षा न करणीया भवति। उदाहरणाय यदि अर्थः अस्ति तत्र तथापि अर्थः न स्वीकरणीयः भवति, कुत्रचित् तर्केण करणीयं भवति। उदाहरणाय गृहं सम्मार्ष्टि इति एकं वाक्यं वेदे अस्ति। गृहं सम्मार्ष्टि, गृहं नाम अत्र पात्रम् इत्यर्थः। यज्ञे यस्य पात्रस्य उपयोगः भवति तत् पात्रम् इत्यर्थः। तत्र गृहम् इति एकवचनस्य प्रयोगः। गृह इति पात्रार्थः अस्ति, तेन सह एकवचनत्वमपि अस्ति। इदानीं किं भवति, वयं तत्र एकवचनं तत्र अर्थः अस्ति विद्यते। यदि एकवचनस्य अर्थं वयं स्वीकुर्मः तर्हि यज्ञस्य एकस्य पात्रस्यैव प्रक्षालनं भवति, अन्येषां पात्राणां बहूनां पात्राणां प्रक्षालनं न भवति। कारणं किमस्ति, तत्र एकवचनमस्ति। एकवचनम् इत्युक्ते एकस्य गृहस्य इति अर्थः अस्ति, अर्थः विद्यते तत्र। तर्हि तस्य अर्थस्य स्वीकरणं वयं कुर्मः चेत् किं भवति, यज्ञोपयोगिनां बहूनां पात्राणां सम्मार्जनं न भवति, प्रक्षालनं न भवति। तस्मात् तत्र किं करणीयं भवति, गृहं सम्मार्ष्टि इत्यत्र एकवचनस्य अविवक्षा करणीया भवति। अर्थात् एकवचनस्य अर्थस्य तितिक्षा करणीया, एकवचनं न स्वीकरणीयम् अस्माभिः। गृहं सम्मार्ष्टि इति गृहपदे वर्तमानस्य एकवचनस्य तत्र अविवक्षा अस्ति, परिगणना नास्ति इत्यर्थः। वेदे अस्ति गृहं सम्मार्ष्टि, तर्हि अविवक्षा करणीया, तर्केण भवति, तर्केण करणीयं भवति। तथा कोऽपि नियमः नास्ति एतस्य अविवक्षा करणीया इति। तत् कथं भवति, तत् तर्केण भवति, तत्र तर्केण करणीयं भवति। गृहं सम्मार्ष्टि इति उदाहरणं। तर्हि गृहम् इत्यत्र यदि एकवचनमस्ति तस्य अविवक्षा करणीया, तद् विवक्षितं नास्ति। अर्थात् एकस्य गृहस्यैव प्रक्षालनम् इति नास्ति, एकस्य गृहस्य एकस्य पात्रस्य प्रक्षालनम् इति नास्ति, बहूनां पात्राणां सम्मार्गः सिद्ध्यति इति कारणेन तत्र किमस्ति, अविवक्षा इति अस्ति, तत्र तर्कः अपेक्षितः। द्वितीयमस्ति पारार्थ्यम् इति अस्ति। पारार्थ्यम् इत्युक्ते कुत्रचित् परोद्देशप्रवृत्तकृतिव्याप्यत्वरूपम् अङ्गत्वम् इति। तत्र एवमस्ति, तत्र उदाहरणाय तत्र एवमस्ति, यदा कुत्रचित् परार्थतापि स्वीकरणीया भवति। यदा उदाहरणं वदामि अहम्, एकं वाक्यं पश्यतु। कागेभ्यो दधिरक्ष्यताम् इति अस्ति एकं वाक्यं। कोऽपि बालकः उपविष्टः गृहे, माता किमपि दधि तत्र उष्णतायाम् आनीय स्थापितवती, कदाचित् तत् इतोपि किञ्चित् अम्लं भवतु इति वा केनापि कारणेन। तर्हि बालकम् उद्दिश्य माता वदति काकेभ्यो दधिरक्ष्यताम् इति, अर्थात् काकेभ्यः। अरे काकेभ्यो दधिरक्ष्यताम् इत्युक्ते केवलं काकः आगत्य दधि खादति चेदेव रक्षणीयम् इति अस्ति वा? यदि तत्र शुनकः वा मार्जारः वा आगत्य दधि अस्ति तत्र शिरः स्थापयति चेत् रक्षणीयं नास्ति वा?
अर्थः अस्ति तथा। काकः इति उपलक्षणमस्ति तत्र। काकः इति उपलक्षणमस्ति। काकेभ्यो दधिरक्ष्यताम् इत्युक्ते केवलं काकः आगत्य खादति इति नास्ति। मार्जारः आगत्य खादति चेदपि तस्य रक्षणं करणीयं। शुनकः आगत्य करणीयं चेदपि करणीयं भवति। तर्हि अन्ये परार्थाः तत्र स्वीकरणीयाः भवन्ति। तर्हि तदर्थं किं तर्कः अपेक्षितः भवति। तत्र प्रकृते यः काकशब्दः तद् उपलक्षणमिति ज्ञातव्यं भवति। तद् उपलक्षणमिति ज्ञातव्यं चेत् तदर्थं तर्कः अपेक्षितः। तत्र एवमस्ति। तत्र बर्हिर्देव सदनं दामि इति तत्र एकम् उदाहरणवाक्यम् उक्तमस्ति। तत्र पर इति अस्ति। बर्हिर्देव सदनं दामि इति मन्त्रमस्ति। तत्र एवमस्ति। अग्निहोत्रमस्ति। अग्निहोत्रं तथा दधि एतद्वयमपि तत्र कृतिविषयः अस्ति। तत्र परार्थं पर स्वर्गस्य अथवा अग्निहोत्रम् इति द्वयोः कृते पुरुषेण किं करणीयम् इति प्रतिपादितमस्ति। तत्र किमस्ति? स्वर्गं प्रति अग्निहोत्रं प्रति दधि इति अङ्गं भवति। तर्हि एवं बर्हिः देव सदनं दामि, बर्हिः देव सदनं दामि इत्यत्र मन्त्रे दामि इति पदेन तत्र छेदनार्थकः अस्ति। तेन कारणेन सः अर्थः लवनं छेदनम् इत्यर्थे भवति तस्य प्रयोगः। तर्हि तदर्थम् एतदेतत् छेदनं कृत्वा आनेतव्यम् इत्यर्थः भवति। तत्र मन्त्रविषयः यज्ञविषयः अहमपि तस्मिन् विषये अधिकं न जानामि, केवलं विवरणं कृतवान्, तावदेव अस्ति। तृतीयः विषयः अस्ति लैङ्गिकी व्यक्तिः। सूचना, लिङ्गम् इत्युक्ते सूचना, लैङ्गिकी व्यक्तिः अर्थात् व्यक्तता, सूचनया तत्र अवगन्तव्यं भवति। कुत्रचित् अन्यत्र सूचना भवति, ततः एकस्य अर्थः निर्धारणीयः भवति। इति लैङ्गिकी व्यक्तिः, अभिव्यक्तिः इत्यर्थः। तत् कथं भवति? उदाहरणाय अक्ताः शर्कराः उपदधाति इति एकं वाक्यं मन्त्रे। अक्ताः शर्कराः उपदधाति। शर्करा इत्युक्ते अत्र यद् यज्ञस्य कृते यत्किमपि निर्मातव्यं भवति, पाकः करणीयः भवति, तस्य कृते यद् चुल्लिका भवति, तदर्थं यः शिलाखण्डाः, चुल्ली बनाने के लिए जो पत्थर है तदस्ति शर्करा इति। तत्र यत्किमपि पाकः करणीयः ततः पूर्वं किं करणीयं भवति? अक्ताः उपदधाति इति। तत्र अक्ताः इत्युक्ते कः अर्थः? अक्ताः इत्युक्ते लेपनयोग्यवस्तुविशेषाः। तद् तैलमपि भवितुमर्हति, घृतमपि भवितुमर्हति, डाल्डा अपि भवितुमर्हति। यत्किमपि वा भवतु अक्तं, तद् लेपनं करणीयं शिलासु इति अस्ति। यत्र यज्ञस्य कृते यः शिलाखण्डाः भवन्ति अग्निपाकार्थं, तत्र प्रथमं किं करणीयम्? अक्ताः उपदधाति। अक्ताः इत्युक्ते लेपनद्रव्यं। तर्हि कीदृशं लेपनद्रव्यं तत्र करणीयम् इति तत्र वाक्ये नास्ति। तर्हि सूचना अस्ति वा? सूचना अस्ति। अग्रे एका सूचना अस्ति। तेजो वै घृतम् इति वदति। घृतं तेजः इति वदति। घृतं तेजः एव इति घृतस्य वैभवं वर्णयति। तर्हि अत्र लेपनद्रव्यं घृतमेव भवेत् इति अस्माभिः अर्थः स्वीकरणीयः। कारणं तत्र घृतस्य महत्त्वं प्रतिपादयति, स्तुतिं करोति घृतस्य एकत्र किञ्चिदग्रे। तर्हि तत्र लेपनद्रव्यमस्ति घृतं। तर्हि घृतस्य स्तुतिं करोति चेत् लेपनद्रव्येषु अत्युत्तममस्ति घृतम् इति तत्र वर्णनं करोति। तर्हि तस्मात् सूचनात् सा सूचना अस्ति। तस्मात् किम् अवगन्तव्यं भवति? अत्र अक्ताः इत्युक्ते घृतः इति, घृतमिति अस्माभिः अर्थः स्वीकरणीयः इति।
तत्र घृतम् उपयुज्य शर्कराः उपददाति, अर्थात् घृतम् उपयुज्य शर्कराणां लेपनं करणीयम् इति अस्माभिः तर्कः करणीयः भवति। तर्हि एतत् सर्वम् अत्र घृतस्य स्तुतिः एका सूचना अस्ति। तं सूचकं स्वीकृत्य तत् सूचकं स्वीकृत्य अस्माभिः तत्र तर्कः कृत्वा ऊहः करणीयः इत्यर्थः। तर्हि तर्कस्य महत्त्वं प्रतिपादयितुं विषयत्रयम् अत्र उपस्थापितम्। अविवक्षा, पारार्थ्यं, लैङ्गिकी व्यक्ति। तदेव सतः अविवक्षा, पारार्थ्यम्, अर्थस्य लैङ्गिकी व्यक्ति इति बहुविधः न्यायः तात्पर्यनिर्णयः तर्केण व्यवतिष्ठते इति उक्तम्। तर्केण व्यवतिष्ठते, प्रविभज्यते, तर्केण प्रविभज्यते, क्रियते इत्यर्थः। तर्केण इत्युक्ते मीमांसया प्रविभज्यते। एवं प्रतिपत्तिः, एवं बहुविधः न्यायः इत्युक्ते तात्पर्यनिर्णयः इत्यर्थः। बहुविधः तात्पर्यनिर्णयः तर्केण इत्युक्ते मीमांसया प्रविभज्यते, क्रियते इत्यर्थः। एतत् किञ्चित् विवरणात्मकः श्लोकः, तत्र गूढार्थः अस्ति, तेन कारणेन किञ्चित् दीर्घं विवरणं जातं। पुनः अन्वयं पश्यामः। सतः अविवक्षा, पारार्थ्यम्, अर्थस्य लैङ्गिकी व्यक्ति, अर्थस्य सांकेतिक शक्तिस्वीकारः इति अर्थः। इति बहुविधः न्यायः तर्केण प्रविभज्यते इति आशयः। प्रविभज्यते तावदेव। पठामि। सतो विवक्षा पारार्थ्यम्, सतो विवक्षा पारार्थ्यम्, व्यक्तिरर्थस्य लैङ्गिकी, व्यक्तिरर्थस्य लैङ्गिकी इति न्यायो बहुविधः, इति न्यायो बहुविधः तर्केण प्रविभज्यते। तर्केण प्रविभज्यते।